your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Hold. Hold. ओम श्री गणेशाय नमः। ओम श्री सरस्वत्यै नमः। ओम श्री गुरुभ्यो नमः। समस्त जन कल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरम्। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं प्राणान्नमो भगवते पुरुषाय तुभ्यम्। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। कपाटतोरणवतीं सुविभक्तान्तरापणां सर्वयन्त्रायुधवतीं भूषितां सर्वशिल्पिभिः। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Valmiki Ramayana session. We are in Balakanda's 5th Sarga. In that we have seen first 10 verses. It's a description of beautiful Ayodhya Puri going on. I hope you all have read a little bit and come so that you can enjoy the verses and we can progress as fast as possible with the greed and desire of able to read Ramayana and complete it as well, and probably do many more rounds as well. Let this be the Sankalpa, and let's begin. Are there any kids in the session today? No. Okay. Do we start as usual with Balama? Balama, you can unmute yourself. We start with number 11. Sutamaghada sambadham. Sudamagada sampadam. Srimatim matula prabham. Srimati Madula Prabham. Srimati matula prabham. Srimati Atula Prabham. Atula prabham. Srimati Tula Prabham. Srimati matula prabham. Srimati tula. Srimati matula prabham. Srimati Tula Prabham. Tula no. Atula. Atula. Srimati Atula Prabham. Uchchatala dhvajavati. Uchchatala
Uchchat. उच्चाटलात्वतीं You listen, na? Uchchatal. So double cha, double ta. Uchchatal. उच्चाटलात्वतीं Uchchatal उच्चाटलात् उच्चाटलाध्वजवतीं Chatala, you are saying, no? It is not tala. It is tala, not tala. Tala. Uchchatala. उच्चा उच्चाटाल उच्चाटाललत दजीं Dhvaja, dhvaja. ध्वज ध्वजवतीं Uchchataladhvajavati. Ladhvaja. La is a dvitva. उच्चाटालध्वजवतीं Shatagni shatasankula. तदग्नि सदसङ्गुलां Sutamagada sambadha. Shrimati matula prabha. सुधाद सुधावकदा सम्पदां श्रीमतीं Sutamagada. सम्पदां श्रीमतीम् अतुलप्रभां Uchchataladhvajavati. Shatagni shatasankula. उच्चाटला उच्चाटला Tala, not tala. Don't say उच्चाटला tala. Say tala, my dear. उच्चालाट Uchchalata is also not there. Uchchatala. उच्चाटाल उच्चाट्वाल ध्वजवतीं सदग्नि सदा सङ्गुलां Okay, read the full verse. सुधा सुधाम कदा सम्पदां श्रीमतीम् अतुलप्रभां उच्चाटाल Sutamagada sambadha. उच्चाट्वाल ध्वजवतीं सदग्नि सदा सङ्गुलां Sutamagada. Okay, we'll have to be correctly saying. Okay, next. Vadhunataka sanghaischa. वधूनाटकसङ्गैश्च Sanghaischa. सङ्गैश्च Gaicha no. Ghaischa. गैश्च Ghaischa is also there. गैश्च Hmm. वधुना वधूनाटकसङ्गैश्च Sangaich, you are saying. It no, it's not सङ्गैश्च gaich. Gaish. Sha is there, no? Sh. Gaish. सङ्गैश्च Sh. Sh. Gaish. सङ्गैश्च SH. Sh. Sanghaish. सङ्गैश् ish must come there. Okay. सङ्गैश्च Ah. Sanyuktam sarvatah purim. संयुक्तां सर्वदा पुरीं Dhyanam ravapnopetam. उद्यानां रावणोपेतां Mahatim salamekhalam. महतीं सालमेकलां वधूनाटकसङ्घैश्च संयुक्तां सर्वतः पुरीम्. वधूनाटकसङ्गैश्च संयुक्तां सर्वदा पुरीं उद्यानां उद्यानं रमणोपेतां महतीं सालमेखलाम्. उद्यानां रावणोपेतां Ravana महतीं is not साल there. Ravana is not there. Udyanamra. Amra is mango. You are bringing Ravana in the mango. उद्यानां रावणोपेतां महतीं चालमेकलां सालमेकलां वधूनाटकसङ्गैश्च संयुक्तां सर्वदा पुरीं सङ्गैश्च सर्वदा संयुक्तां सर्वदा पुरीं उद्यानां वनोपेतां महतीं सालमेकलां
Very good. वधूनाटकसङ्घैश्च संयुक्तां सर्वतः पुरीम् उद्यानां रवणोपेतां महतीं सालमेखलां दुर्गगम्भीरपरिखाम् दुर्गगम्भीरपरिकां हम महाप्राण परिखां करेक्ट दुर्गामन्यैर्दुरासदाम् दुर्गामय्यर्तु रासतां दुर्गामन्यैर् दुर्गामन्यर्तु दुर्गामन्यैर् दुर्गामन्यैर् दुरासदाम् दुरासरां वाजिवारणसम्पूर्णाम् वाजिवारणसम्पूर्णां गोभिरुष्ट्रैः खरैस्तथा गोपीरुष्ट्रैकरैस्ततां दुर्गगम्भीरपरिखाम् दुर्गामन्यैर्दुरासदाम् गम्भीरपरिखां दुर्गामयीन्दुर् दुरा दुरासतां वाजिवारणसम्पूर्णाम् गोभिरुष्ट्रैः वाजीवारणसम्पूर्णां गोपीरुष्ट्रैकरैस्ततां Again. दुर्गगम्भीरपरिकां दुरासतां वाजीवारणसम्पूर्णां गोपीरुष्ट्रैकरैस्ततां दुर्गगम्भीरपरिखाम् दुर्गामन्यैर्दुरासदाम् वाजिवारणसम्पूर्णाम् गोभिरुष्ट्रैः सामन्तराजसङ्घैश्च सामन्तराजसङ्कैश्च कैश्च we don't accept घैश्च half ish has to happen. सङ्कैश्च Correct. बलिकर्मभिरावृताम् बलिकर्म प्रवावृतां प्रवावृतां Every word has to be बलिकर्म done. परिकल्म प्रवावृतां Bhira. पिरावृतां बलिकर्म पिरावृतां कर्मभिः आवृताम् परिकर्मभिरावृताम् परिकर्म पिरावृतां नानादेशनिवासैश्च नानादेशनिवासैश्च वणिग्भिरुपशोभिताम् वणिक्भिरुपशोभितां Very good. सामन्तराजसङ्घैश्च बलिकर्मभिरावृताम् सामान्तराजसङ्घैश्च Sama is not there. Samantara. सामन्तराजसङ्घैश्च बलिकर्म पिरावृतां Very good. नानादेशनिवासैश्च वणिग्भिरुपशोभिताम् नानादेशनिवसैश्च निवासैश्च वाणी सैश्च that ish let the tongue move nicely. नानादेशनिवासैश्च बलिकर्म पिरावृतम् वणिग्भिरुपशोभिताम् बलिकर्म पिरावृताम् No, second line you read. So the last part Yes. is but वणिग्भिरुपशोभिताम्. वणिक्रूप शोभिताम् नानादेशनिवैश्च निवासैश्च निवासैश्च सैश्च
निवासै निवासैश्च वणिकृपा शोभितां मणिग्विरूपशोभितां वणिग्भिरुपशोभिताम् वणिक्. मणिग्विरूपशोभितां Okay. Say the full verse. सामन्तराजसङ्गश्च सामन्तराज फलिकर्मभिरावृतां नानादेशनिवासैश्च वणिक्विरूपशोभितां सामन्तराजसङ्घैश्च बलिकर्मभिरावृता नानादेशनिवासैश्च वणिग्भिरुपशोभिता प्रासादैरत्नविकृतैः प्रासादैरत्नविकृतैः पर्वतैरिव शोभिता पर्वतैरूपशोभिताम् कूटागारैश्च सम्पूर्णाम् कूटाकारैः च सम्पूर्णाम् इन्द्रस्येवामरावतीम् वामरावतीम् इन्द्रस्येवामरावतीम् इन्द्रस्येवामरावतीम् प्रासादैरत्नविकृतैः पर्वतैरिव शोभिता प्रासादैरत्नविकृतैः पर्वतैरूपशोभिताम् पर्वतैरिव कूटागारैश्च सम्पूर्णा इन्द्रस्येवामरावतीम् कूटकारैः च सम्पूर्णाम् इन्द्रस्य वामराविताम् Say, read anything, no? प्रसादैरत्नविकृतैः पर्वतैरूपशोभिताम् कूटाकारैः च सम्पूर्णाम् इन्द्रस्य वामरावतीम् The Kutagarishcha, say the second line again. कूटाकारैः च सम्पूर्णाम् इन्द्रस्य Kutagarishcha. कूटाकारैः च Don't say, no? That ish sound make, that effort to make sure. Kutagarishcha. कूटाकारश्च इन्द्रस्य Purnam. सम्पूर्णाम् इन्द्रस्य Indrasyevaamaravatим. इन्द्रस्य रामवारदीम् Not anyhow. Amaravati, you know, right? Indra's place is Amaravati. Correct. So it is Indrasyevaamaravatим. इन्द्रस्येवामरावतीम् प्रासादैरत्नविकृतैः पर्वतैरूपशोभिताम् कूटाकारैश्च सम्पूर्णाम् इन्द्रस्येवामरावतीम् Good. Good, Amma. Good. Well done. Good. Slowly, slowly, we will improve. We'll get there. Effort. Effort of moving the tongue is needed. Very well done, Amma. Thank you, ma'am. You call me Varsha. Don't call me. प्रासादैरत्नविकृतैः पर्वतैरिव शोभिता कूटागारैश्च सम्पूर्णा इन्द्रस्येवामरावतीम्. Those who have to chant, volunteer, please raise your hands. Okay, Dhanush, come over. First we'll do with Dhanush, then Padmaji we will do with you. Okay, one person only will do it. Chitramashtapadakaram. Madam, I raised my this one. Yeah, first we are doing the kids part. So Balama is in kids part, Dhanush is in the kids part. I'm seeing your hands raised. There will be so many chances. So no need to worry. You will get your chance. Chitramashtapadakaram. चित्रामष्टापदाकारां Varanari Ganayutam.
वरनारिगणायुताम् सर्वरत्नसमाकीर्णाम् सर्वरत्नसमाकीर्णाम् समाकीर्णाम् सर्वरत्नसमाकीर्णाम् विमानगृहशोभिता विमानगृहशोभिताम् चित्रामष्टापदाकारा वरनारीगणायुता चित्रामष्टापदाकाराम् वरनारिगणायुताम् Tari, that it's a dirgha, no? So you pause over there, then that tune will be Vananari Gana Yutam Gana. So wherever there is dirgha, if you hold on to dirgha, then the tune fits in correctly. चित्रामष्टापदाकाराम् वरनारिगणायुताम् सर्वरत्न समाकीर्णा विमानगृहशोभिताम् सर्वरत्नसमाकीर्णाम् विमानगृहशोभिताम् चित्रामष्टापदाकाराम् वरनारिगणायुताम् सर्वरत्नसमाकीर्णाम् विमानगृहशोभिताम् चित्रामष्टापदाकारा वरनारीगणायुता सर्वरत्नसमाकीर्णा विमानगृहशोभिता गृहगाढामविच्छिद्रा गृहगाढामविच्छिद्राम् वेरी गुड समभूमौ निवेशिता समभूमो निवेशिताम् शालितण्डुलसम्पूर्णाम् शालितण्डुलसम्पूर्णाम् इक्षुकाण्डरसोदका मिक्षुकाण्डरसोदक सम्पूर्णाम् म has gone balance is e इक्षुकाण्डरसोदका इक्षुकाण्डरसोदकाम् गृहगाढामविच्छिद्रा समभूमौ निवेशिताम् गृहगाढामविच्छिद्राम् समभूमो निवेशिताम् शालितण्डुलसम्पूर्णा इक्षुकाण्डरसोदका शालितण्डुलसम्पूर्णाम् इक्षुकाण्डरसोदकाम् गृहगाढामविच्छिद्राम् समभूमो again गृहगाढामविच्छिद्राम् why da has happened dha गृहगाढा dha महाप्राण गृहगाढामविच्छिद्राम् समभूमौ निवेशिताम् शालितण्डुलसम्पूर्णाम् इक्षुकाण्डरसोदकाम् very good गृहगाढामविच्छिद्रा समभूमौ निवेशिता शालितण्डुलसम्पूर्णा इक्षुकाण्डरसोदका दुन्दुभीर्मृदङ्गैश्च दुन्दुभिर्भिमुद् दुन्दुभीर्मृदङ्गैश्च दुन्दुभिर्मृदङ्गैश्च again दुन्दुभिर्मृदङ्गैश्च correct वीणाभिः पणवैस्तथा वीणाभिः पणवैस्तथा नादितामृषमत्यर्थम् नादितां भृशमत्यैस्तथा
मत्यर्थै मत्यर्थै थम मत्यर्थं yair no नादितां yai is not there tyartham मत्यर्थं नादितां भृशमत्यर्थं पृथिव्यान्तामुत्तमाम् पृथिव्यां तामुनुत्तमां मुत्तम तामनुत्तम तामनुत्तमाम् तामनुत्तमां दुन्दुभिर्भिर्मृदङ्गैश्च वीणाभिः पणवैस्तथा दुन्दुभिर्मृदङ्गैश्च वीणाभिः पणवैस्तथा नादितां भृशमत्यर्थम् पृथिव्यान्तामनुत्तमाम् नादितां भृशमत्यर्थं पृथिव्यों तामनुत्तमां दुन्दुभिर्मृदङ्गैश्च वीणाभिः पणवैस्तथा नादितां भृशमत्यर्थं पृथिव्यों तामनुत्तमाम् पृथिव्यान्तामनुत्तमाम् दुन्दुभिर्मृदङ्गैश्च वीणाभिः पणवैस्तथा नादितां भृशमत्यर्थम् पृथिव्यान्तामनुत्तमाम् विमानमिव सिद्धानाम् विमानमिव सिद्धानां तपसाधिगतं दिवि तपसाधिगतं दिवि दिवि सुनिवेशितवेश्मान्ताम् सुने सुनिविशि सुनि सुनि सुनिवेशित सुनिवेशित वेश्मान्ताम् वेश्मान्ताम् नरोत्तमसमावृताम् नरोत्तमसमावृताम् विमानमिव सिद्धानां तपसाधिगतं दिवि विमानमिव सिद्धानां तपसाधिगतं दिवि तपसाधिगतं दिवि अनुस्वारज नकारा दिवि द अल्प प्राण तपसाधिगतं दिवि सुनिवेशितवेश्मान्तां नरोत्तमसमावृताम् सुनिवेशितवेश्मान्तां नरोत्तमसमावृताम् विमानमिव सिद्धानां तपसाधिगतं दिवि सुनिवेशितं वेश्मान्तां नरोत्तमसमावृताम् विमानमिव सिद्धानां तपसाधिगतं दिवि सुनिवेशितवेश्मान्तां नरोत्तमसमावृतां ये च बाणैर्न विद्यन्ते ये च बाणैर्न विद्यन्ति विविक्तमपरापरम् विविक्तमपरापरम् शब्दवेद्यं च विततम् शब्दवेद्यं च विततम् लघुहस्ता विशारदाः लघुहस्ता विशारदाः ये च बाणैर्न विद्यन्ति विविक्तमपरापरम् ये च बाणैर्न विद्यन्ति विविक्तमपरापरम् शब्दवेद्यं च विततम् लघुहस्ता विशारदाः शब्दवेद्यं च विततम् लघुहस्ता विशारदाः ये च बाणैर्न विद्यन्ति विविक्तमपरापरम् शब्दवेद्यं च विततम्
लघुहस्ता विशारदाः ये च बाणैर्न विद्यन्ते विविक्तमपरापरम् शब्दवेद्यं च विततं लघुहस्ता विशारदाः. Excellent, Dhanush. Well done. Padmaji. सिंहव्याघ्रवराहाणाम् सिंहव्याघ्रवराहाणाम् मत्तानान्नदतां वने मत्तानान्नदतां वने हन्तारो निशितैः शस्त्रैः हन्तारो निशितैः शस्त्रैः शस्न शस् हन्तारो निशितैः शस्त्रैः not shash shas sa, it is not sh, shastraihi not shastraihi. शस्त्रैः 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 Mhm. हन्तारो निशितैः शस्त्रैः Not shash, my dear, not shash, shas. हन्तारो निशितैः शस्त्रैः बलात् बाहुबलैरपि बलात् बाहुबलैरपि सिंहव्याघ्रवराहाणां मत्तानान्नदतां वने सिंहव्याघ्रवराहाणां मत्तानान्नदतां वने हन्तारो निशितैः शस्त्रैः बलात् बाहुबलैरपि हन्तारो निशितैः शस्त्रैः बलात् बाहुबलैरपि सिंहव्याघ्रवराहाणां मत्तानान्नदतां वने हन्तारो निशितैः शस्त्रैः बलात् बाहुबलैरपि. Very good. सिंहव्याघ्रवराहाणां मत्तानान्नदतां वने हन्तारो निशितैः शस्त्रैः बलात् बाहुबलैरपि तादृशानां सहस्रैस्ताम् तादृशानां तादृशानां सहस्रैस्ताम् तादृशानां सहस्रैस्ताम् अभिपूर्णां महारथैः अभिपूर्णां महारथैः पुरीमावासयामास पुरीमावासयामास not Puri. पुरीमावासयामास पुरीमावासयामास राजा दशरथस्तदा राजा दशरथस्तदा तादृशानां सहस्रैस्ताम् अभिपूर्णां महारथैः तादृशानां सहस्रैस्ताम् अभिपूर्णां महारथैः पुरीमावासयामास राजा दशरथस्तदा पुरीमावासयामास राजा दशरथस्तदा. Read. तादृशानां सहस्रैस्ताम् अभिपूर्णां महारथैः पुरीमावासयामास राजा दशरथस्तदा. तादृशानां सहस्रैस्ताम् अभिपूर्णां महारथैः पुरीमावासयामास राजा दशरथस्तदा तामग्निमद्भिर्गुणवद्भिरावृता गुणवद्भिरावृता द्विजोत्तमैर्वेदषडङ्गपारगैः द्विजोत्तमैर्
वेदषडङ्गपारगैः वेदषडङ्गपारगैः सहस्रदैः सत्यरतैः सहस्रदैः नो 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 सहस्रदैः सत्यरतैर्महात्मभिः सहस्रदैः सहस्रदैः सत्यरतैर्महात्मभिः सहस्रदैः सत्यरतैर्महात्मभिः महर्षिकल्पैऋषिभिश्च केवलैः महर्षिकल्पैर्षिभिश्च केवलैः ऋषिभिश्च केवलैः ऋषि भी दीर्घ महर्षिकल्पैऋषिभिश्च केवलैः महर्षिकल्पैर्षिभिश्च केवलैः तामग्निमद्भिर्गुणवद्भिरावृता द्विजोत्तमैर्वेदषडङ्गपारगैः तामग्नि तामग्निमद्भिर्गुणवदि तामग्निमद् गुणवद्भिरावृताम् तामग्निमद्भिर्गुणवृद्भिरावृताम् द्विजोत्तमैर्वदशङ्गपारगैः वेद वेद वदनु not vada द्विजोत्तमैर्वदशङ्गपारगैः my dear ved द्विजोत्तमैर्वेदषडङ्गपारगैः सहस्रदैः सत्यरतैर्महात्मभिः महर्षिकल्पैऋषिभिश्च केवलैः सहस्रदैः सत्यरतैर्महात्मभिः महर्षिकल्पैर्षिभिश्च केवलैः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चमः सर्गः बालकाण्डे पञ्चमः सर्गः हरि ओम् हरि ओम् say that line and complete with this ॐ तत्सत् इत्यार्षे श्रीमद् no रामायणे तामग्निमद्भिः तामग्निमद्भिर्गुणवद्भिरावृताम् द्विजोत्तमैर्वेदषडङ्गपारगैः सहस्रदैः सत्यरतैर्महात्मभिः महर्षिकल्पैर्षिभिश्च केवलैः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चमः सर्गः हरि ओम् तामग्निमद्भिः yeah you've done well Padmaji excellent good speed also तामग्निमद्भिर्गुणवद्भिरावृताम् द्विजोत्तमैर्वेदषडङ्गपारगैः सहस्रदैः सत्यरतैर्महात्मभिः महर्षिकल्पैऋषिभिश्च केवलैः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चमः सर्गः हरि ओम् जय श्री राम now Padmaji still you have to continue two more verses no you did only 3 verses 2 more verses you have to do where is Padmaji come over षष्ठस् we go into the 6th one षष्ठः सर्गः तस्यां पुर्याम् अयोध्यायाम् तस्यां पुर्याम् अयोध्यायाम् वेदवित् सर्वसङ्ग्रहः वेदवित् सर्वसङ्ग्रहः
दीर्घदर्शी महातेजाः दीर्घदर्शी महातेजाः पौरजानपदप्रियः पौरजानपदप्रियः इक्ष्वाकुणामतिरथः इक्ष्वाकुणाम इक्ष्नो इक्ष्व इक्ष्वाकुणामतिरथः यज्वा धर्मपरो वशी यज्वा धर्मपरो वशी महर्षिकल्पो राजर्षिः महर्षिकल्पो राजर्षिः त्रिषु लोकेषु विश्रुतः त्रिषु लोकेषु विश्रुतः अस्यां पुर्यामयोध्यायां वेदवित् सर्वसङ्ग्रहः तस्यां पुर्यामयोध्यायां वेदवित् सर्वसङ्ग्रहः दीर्घदर्शी महातेजाः पौरजानपदप्रियः दीर्घदर्शी महातेजाः पौरजानपदप्रियः इक्ष्वाकूणामतिरथः यज्वा धर्मपरो वशी इक्ष्वाकुणामतिरथः यज्वा धर्मपरो इक्ष्वाकूणामतिरथः ट्यून् इश्वानो प्लीज इश्वानो इक्ष्वाकुणामतिरथः यज्वा धर्मपरो वशी महर्षिकल्पो राजर्षिः त्रिषु लोकेषु विश्रुतः महर्षिकल्पो राजर्षिः Why you have to स्त्रीषु do like that? Why can't you just replicate what I have chanted? महर्षिकल्पो राजर्षिः त्रिषु लोकेषु विश्रुतः महर्षिकल्पो राजर्षिः महर्षिकल्पो राजर्षिः त्रिषु लोकेषु त्रिषु no त्रिषु विश्रुतः लोकेषु त्रिषु is not there त्रिषु short त्रिषु लोकेषु विश्रुतः त्रिषु लोकेषु विश्रुतः the two lines two verses तस्यां पुर्यामयोध्यायां वेदवित् सर्वसङ्ग्रहः दीर्घदर्शी महातेजाः पौरजानपदप्रियः इक्ष्वाकुणामतिरथः यज्वा धर्मपरो वशी महर्षिकल्पो राजर्षिः त्रिषु लोकेषु विश्रुतः well done nice good तस्यां पुर्यामयोध्यायां वेदवित् सर्वसङ्ग्रहः दीर्घदर्शी महातेजाः पौरजानपदप्रियः इक्ष्वाकूणामतिरथः यज्वा धर्मपरो वशी महर्षिकल्पो राजर्षिः त्रिषु लोकेषु विश्रुतः वेङ्कटेश जी बलवान् निहता मित्रः बलवान् निहता मित्रः बलवान् no is not there हलन्त बलवान् निहता मित्रः बलवान् निहता मित्रः मित्रवान् विजितेन्द्रियः मित्रवान् विजितेन्द्रियः धनैश्च सञ्चयैश्चान्यैः धनैश्च सञ्चयैश्चान्यैः धनैश्च सञ्चयैश्चान्यैः चक्रवैश्रवणोपमः शक्रवैश्रवणोपमः यथा मनुर्महातेजा यथा
महतो तेजा महतो नो महातेज यथा मनुर्महातेजा लोकस्य परिरक्षिता लोकस्य परिरक्षिता तथा दशरथो राजा तथा दशरथो राजा लोकस्य परिरक्षिता लोकस्य परिरक्षिता बलवान् निहता मित्रः मित्रवान् विजितेन्द्रियः बलवान् निहता मित्रः मित्रवान् विजितेन्द्रियः धनैश्च सञ्चैश्चान्यैः शक्रवैश्रवणोपमः धनैश्च सञ्चयैश्चान्यैः शक्रवैश्रवणोपमा यथा मनुर्महातेजा लोकस्य परिरक्षिता यथा मनुर्महातेजा लोकस्य परिरक्षिता तथा दशरथो राजा लोकस्य परिरक्षिता तथा दशरथो राजा लोकस्य परिरक्षिता बलवान् निहता मित्रः मित्रवान् विजितेन्द्रियः धनैश्च संचयैश्चान्य सञ्चयैः धन धनैश्च सञ्चयैश्चान्यैः शक्रवैश्रवणोपमः यथा यथा ख यथा महाप्राण यथा मनुर्महातेजा लोकस्य परिरक्षिता तथा दशरथो राजा लोकस्य परिरक्षिता बलवान् निहता मित्रः मित्रवान् विजितेन्द्रियः धनैश्च सञ्चयैश्चान्यैः शक्रवैश्रवणोपमः यथा मनुर्महातेजा लोकस्य परिरक्षिता तथा दशरथो राजा लोकस्य परिरक्षिता तेन सत्याभिसन्धेन तेन सत्याभिसन्धेन त्रिवर्गमनुतिष्ठता त्रिवर्गमनुतिष्ठता पालिता सा पुरी श्रेष्ठा पालिता सा पुरी श्रेष्ठा इन्द्रेणेवामरावती इन्द्रेणेवामरावती तस्मिन् पुरवरे हृष्टा तस्मिन् पुरवरे हृष्टा धर्मात्मानो बहुश्रुताः धर्मात्मानो बहुश्रुताः नरास्तुष्टा धनैः स्वैः नरास्तुष्टा धनैः स्वैः अलुब्धा सत्यवादिनः अलुब्धा सत्यवादिनः नाल्पसन्निचयः कश्चित् ending. नाल्प सन्निश्चयः कश्चित् निश्चयन सन्निचय सन्निश्चय नाल्प सन्निश्चयस्नि नाल्प सन्निश्चयः कश्चित् आसीत् तस्मिन् पुरोत्तमे आसीत् तस्मिन् आसीत् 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 कश्चित् the half is gone आसीत् आसीत् तस्मिन् पुरोत्तमे कुटुम्बीयो ह्यसिद्धार्थः कुटुम्बीयो सिद्धार्थः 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 कुटुम्बीयो ह्यसिद्धार्थः सिद्धार्थः
correct? Ha is not there. A ki matra is Siddhartha, not Siddharthaha. Okay. Kutumboyo Shya Siddhartha. Kutumbiyo, not Kutumbo. Kutumbiyo hya Siddhartha. Kutumbiyo Shya Siddhartha. Why? Why Mahaprana is missing even at this day? Siddhartha. Kutumbiyo Shya Siddhartha. Haha is not there. It is akara, Siddhartha. Kutumbiyo Shya Siddhartha. Both. Haha. Sometimes you are saying tha and sometimes you are saying tha. So I'm alternatively correcting your Mahaprana and Dirgha. Match both. It is Hrasva Swara and it is Mahaprana. Kutumbiyo hya Siddhartha. Kutumbiyo Shya Siddhartha. Agavashvadhana Dhanyavan. Agavashvadhan Dhanyavan. Kutumbiyo hya Siddhartha. Agavashvadhana Dhanyavan. We'll keep it as Gavashvadhana Dhanyavan. I'll see what to do with the Avagraha. Agava will not be the word. So, we will not break the pada over here. Because Agava is not the word. Gava, Ashwadhana Dhanyavan. So, we'll hold the line together. Kutumbiyo hya Siddhartho Gavashvadhana Dhanyavan. Kutumbiyo Hya Siddhartho Gavashvadhana Dhanyavan. तेन सत्याभिसन्धेन त्रिवर्गमनुतिष्ठता. Sorry, Varsha ji, Go back to the 5th verse. okay, 5th verse. Tena satyabhisandena trivargamanuttishtata. तिष्ठता ठ महाप्राणा. पालिता सा पुरी श्रेष्ठा इन्द्रेणेवामरावती. पालिता सा पुरी श्रेष्ठा इन्द्रेणेवामरावती. तस्मिन् पुरवरे हृष्टा धर्मात्मानो बहुश्रुताः. तस्मिन् पुरवरे हृष्टा धर्मात्मानो बहुश्रुताः. नरास्तुष्टा धनैः स्वैः अलुब्धा सत्यवादिनः. नरासृष्टा धनैः स्वै अलुब्धा स्वैः नरासृष्टा धनैः स्वै अलुब्धा अलुब्धा सत्यवादिनः. नाल्पसनिचयः कश्चित् आसीत् तस्मिन् पुरोत्तमे. नाल्पसन् निश्चय is not there. Nichaya is there. नाल्पसन्निचय कश्चित् आसीत् तस्मिन् पुरोत्तमे. कुटुम्बीयो ह्यसिद्धार्थो गवाश्वधनधान्यवान्. कुटुम्बीयो ह्यसिद्धार्थो गवाश्वधनधान्यवान्. Say all the three together. तेन सत्याभिसन्धेन त्रिवर्गमनुतिष्ठता. पालिता सा पुरी श्रेष्ठा इन्द्रेणेवामरावती. तस्मिन् पुरवरे हृष्टा
धर्मात्मानो बहुश्रुताः नरास्तुष्टा धनैस्वैस्वैः अलुब्धा सत्यवादिनः नाल्पसन्निचयः no नाल्पसन्निचय कश्चित् आसीत् तस्मिन् पुरोत्तमे कुटुम्बीयो ह्यसिद्धार्थो गवाश्वधन धान्यवान् तेन सत्याभिसन्धेन त्रिवर्गमनुतिष्ठता पालिता सा पुरी श्रेष्ठा इन्द्रेणेवामरावती तस्मिन् पुरवरे हृष्टा धर्मात्मानो बहुश्रुताः नरास्तुष्टा धनैः स्वैः अलुब्धा सत्यवादिनः नाल्पसन्निचयः कश्चित् आसीत् तस्मिन् पुरोत्तमे कुटुम्बीयो ह्यसिद्धार्थो गवाश्वधनधान्यवान्। सजीव जी। कामी वा न कदर्यो वा कामी वा न कदर्यो वा नृशंसः पुरुषः क्वचित् नृशंसः पुरुषः क्वचित् द्रष्टुं शक्यमयोध्यायाम् द्रष्टुं शक्यमयोध्यायाम् न विद्वान् न च नास्तिकः नाविद्वान्न च नास्तिकः सर्वे नराश्च नार्यश्च सर्वे नराश्च नार्यश्च धर्मशीलासु संयताः धर्मशीलासु संयताः मुदिताशीलवृत्ताभ्याम् मुदिताशीलवृत्ताभ्याम् महर्षय इवामलाः महर्षय इवामलाः आकुण्डली नामुकुटी नाकुण्डली नामुकुटी नास्रग्वी नाल्पभोगवान् नास्रग्वी नाल्पभोगवान् नामृष्टो न लिप्ताङ्गः नामृष्टो न नामृष्टो न लिप्ताङ्गः नामृष्टो न लिप्ताङ्गः नासुगन्धश्च विद्यते नासुगन्धश्च विद्यते नामृष्टभोजी नादाता नामृष्टभोजी नादाता नाप्यनङ्गदनिष्क तदृक् नाप्यनङ्गदनिष्कधृक् नाहस्ताभरणो वापि नाहस्ताभरणो वापि दृश्यते नाप्यनात्मवान् दृश्यते नाप्यनात्मवान् नानाहिताग्निर्नायज्वा नानाहिताग्निर्नायज्वा न क्षुद्रो वा न तस्करः न क्षुद्रो वा न तस्करः कश्चिदासीदयोध्यायाम् कश्चिदासीदयोध्यायाम् न चावृत्तो न संकरः. न चावृत्तो न संकरः. So this set of verses is describing that there was no one with no ornaments in hand, no mukut on the head, no bangles, no gold, and they were also very shilvan. Nobody had any tendency of robbing anybody. It is saying that like without this nobody was. That means everybody was all Shila Sampanna, Veda Parangata and Atmavan also. It has been described. So all these 5 verses we should inculcate. If we think of Ayodhya, probably we should also get inspired to build these qualities into us. Because Ayodhya Vasis were like that. They are not describing a saint. Normal public, the general public in Ayodhya was like this. So very beautiful verses. Kami, so they were not very Kami or Kadarya. They were, they were not cruel. They were not miser. They were not like very desires, in mind being this. It's very beautiful, these 5 verses are. Kani vana kadaryo va vrushamsah purushah kvachit.
कामी वा न कर्दयो वा नृशंस कदर्य कामी वा न कदर्यो वा नृशंसः पुरुषः क्वचित् द्रष्टुं शक्यमयोध्यायां न विद्वान् न च नास्तिकः द्रष्टुं शक्यमयोध्यायां न विद्वान् न च नास्तिकः सर्वे नराश्च नार्यश्च धर्मशीलासु संयताः सर्वे नराश्च नार्यश्च धर्मशीलाः सुसंयताः उदिता शीलवृत्ताभ्यां महर्षयैवामलाः. Like Maharshis, they were without any sin. Amalaha, like Maharshi Iva. Iva means like Maharshi, Amalaha. No mala into them. Wow. मुदिताशीलवृत्ताभ्यां महर्षय इवामलाः ना कुण्डली ना मुकुटी नास्रग्वीनाल्पभोगवान् ना कुण्डली ना मुकुटी नास्रग्वीनाल्पभोगवान् नामृष्टो न निलिप्ताङ्गः ना सुगन्धश्च विद्यते नामृष्टो न निलिङ्ग नामृष्टो न लिप्ताङ्गः नामृष्टो न लिप्ताङ्गः नामृष्टो न लिप्ताङ्गः नामृष्टो न निलिप्ताङ्गः नासुगन्धश्च विद्यते नामृष्टभोजी नादाता नाप्यनङ्गदनिष्कधृक् नामृष्टभोजी नादाता नाप्यनङ्गदनिष्कधृक् नाहस्ताभरणो वापि दृश्यते नाप्यनात्मवान् नाहस्ताभरणो वापि दृश्यते नाप्यनात्मवान् नानाहिताग्निर्नायज्वा न क्षुद्रो वा न तस्करः नानाहिताग्निर्नाद्यज्वा न क्षुद्रो वा न तस्करः कश्चिदासीदयोध्यायां न चावृत्तो न शङ्करः कश्चिदासीदयोध्यायां न चावृत्तो न शङ्करः कामी वा न कदर्यो वा न श्रंसः पुरुषः क्वचित् द्रष्टुं शक्यमयोध्यायां ना विद्वान् न च नास्तिकः सर्वे नराश्च नार्यश्च धर्मशीलाः सुसंयताः मुदिताशीलवृत्ताभ्यां महर्षय इवामलाः ना कुण्डली ना मुकुटी नास्रग्वीनाल्पभोगवान् नामृष्टो न निलिप्ताङ्गः नासुगन्धश्च विद्यते नामृष्टभोजी नादाता नाप्यनङ्गदनिष्कधृक् नाहस्ताभरणो वापि दृश्यते नाप्यनात्मवान् नानाहिताग्निर्नायज्वा न क्षुद्रो वा न तस्करः कश्चिदासीदयोध्यायां न चावृत्तो न शङ्करः वेरी गुड कामी वा न कदर्यो वा नृशंसः पुरुषः क्वचित् द्रष्टुं शक्यमयोध्यायां न विद्वान् न च नास्तिकः सर्वे नराश्च नार्यश्च धर्मशीलासु संयताः मुदिताशीलवृत्ताभ्यां महर्षय इवामलाः ना कुण्डली ना मुकुटी नास्रग्वीनाल्पभोगवान् नामृष्टो न लिप्ताङ्गः नासुगन्धश्च विद्यते नामृष्टभोजी नादाता नाप्यनङ्गदनिष्कधृक् नाहस्ताभरणो वापि दृश्यते नाप्यनात्मवान् नानाहिताग्निर्नायज्वा न क्षुद्रो वा न तस्करः कश्चिदासीदयोध्यायां न चावृत्तो न शङ्करः. He has 4 hands more, right? The time is up.
Okay, what we'll do, we'll bring two. Nikhila ji and Veena ji, you can join and complete. So my sound to begin with very different, doesn't matter. स्वकर्म निरता नित्यम् स्वकर्मनिरता नित्यम् स्वकर्मनिरता नित्यम् ब्राह्मणा विजितेन्द्रियाः ब्राह्मणा विजितेन्द्रियाः ब्राह्मणा विजितेन्द्रियाः दानाध्ययनशीलाश्च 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 संयताश्च प्रतिग्रहे संयताश्च प्रतिग्रहे संयताश्च प्रतिग्रहे नास्तिको नानृतीवापि नास्तिको नानृतीवापि नास्तिको नानृतीवापि न कश्चिदबहुश्रुतः न कश्चिदबहुश्रुतः न कश्चिदबहुश्रुतः कश्चिदबहुश्रुतः नासूयको न चाशक्तः नासूयको न च काशक्तः न चाशक्तः नासूयको न चाशक्तः नासूयको न चाशक्तः विद्वान् विद्यते क्वचित् न विद्वान् विद्यते क्वचित् न विद्वान् विद्यते क्वचित् न षडङ्गविदन्नास्ति न षडङ्गविदन्नास्ति न षडङ्गविदन्नास्ति न व्रतो न सहस्रदः न व्रतो न सहस्रदः दीनः क्षिप्तचित्तो sorry Veena ji नावृतो न सहस्रदः नावृतो न सहस्रदः न दीनः क्षिप्तचित्तो वा न दीनः क्षिप्तचित्तो वा व्यथितो वापि sorry I was thinking न दीनः क्षिप्तचित्तो वा व्यथितो वापि न दीनः क्षिप्तचित्तो वा like that न दीनः क्षिप्तचित्तो वा व्यथितो वापि कश्चन व्यथितो वापि कश्चन व्यथितो वापि कश्चन स्वकर्म निरता नित्यं ब्राह्मणा विजितेन्द्रियाः कर्मनिरता नित्यं ब्राह्मणा विजितेन्द्रियाः स्वकर्मनिरता नित्यं ब्राह्मणा विजितेन्द्रियाः दानाध्ययनशीलाश्च संयताश्च प्रतिग्रहे दानाध्ययनशीलाश्च संयताश्च प्रतिग्रहे दानाध्ययनशीलाश्च संयताश्च प्रतिग्रहे नास्तिको नानृतीवापि न कश्चिदबहुश्रुतः नास्तिको नानृतीवापि न कश्चिदबहुश्रुतः नास्तिको नानृतीवापि न कश्चिदबहुश्रुतः नासूयको न चाशक्तः न विद्वान् विद्यते क्वचित् नासूयको न चाशक्तः न विद्वान् विद्यते क्वचित् नासूयको न चाशक्तः
न विद्वान् विद्यते क्वचित् न षडङ्गविदन्नास्ति Full line. Full line. न षडङ्गविदन्नास्ति नाव्रतो न सहस्रदः न षडङ्गविदन्नास्ति न व्रतो न सहस्रदः न षडङ्गविदन्नास्ति नावृतो न सहस्रतः न दीनः क्षिप्तचित्तो वा व्यथितो वापि कश्चन नादीनः क्षिप्तचितो नादीनः क्षिप्तचितो वा चित्तो वा व्यथितो डबल त चितो नो चित्तो नादीनः क्षिप्तचित्तो वा व्यथितो वापि कश्चन नॉट व्यथितो व्यथितो नादीनः क्षिप्तचित्तो वा व्यथि व्यथितो वापि कश्चन it's now or no right कश्चन no the beginning nadinah न दीनः न दीनः नदीनः क्षिप्तचित्तो वा व्यथितो वापि कश्चन नॉट व्यथितो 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 नदीनः क्षिप्तचित्तो वा व्यथितो वापि कश्चन all the three स्वकर्मनिरता नित्यं ब्राह्मणा विजितेन्द्रियाः दानाध्ययनशीलाश्च संयताश्च प्रतिग्रहे नासिको नावृती वापि न कश्चिदबहुश्रुतः नासूयको न चाशक्तः न विद्वान् विद्यते क्वचित् न षडङ्गविदन्नास्ति न व्रतो न सहस्रतः न दीनः क्षिप्तचित्तो वा व्यथितो वापि कश्चन. Vikila ji put a message in Daily Gita. We are starting 15 minutes late. Viraji, continue. स्वकर्मनिरता नित्यं ब्राह्मणा विजितेन्द्रियाः दानाध्ययनशीलाश्च संयताश्च प्रतिग्रहे नास्तिको नानृती वापि न कश्चिदबहुश्रुतः नासूयको न चाशक्तः न विद्वान् विद्यते क्वचित् न षडङ्गविदन्नास्ति नावृतो न सहस्रतः न दीनः Navruto. Are you saying Navruto? Navrato. Oh, sorry. Okay. Oh, yeah. Sorry. न षडङ्गविदन्नास्ति नावृतो न सहस्रतः न दीनः क्षिप्तचित्तो वा Dinaha. Because Ksha is there, say the Visarga full. न दीनः क्षिप्तचित्तो वा व्यथितो वापि कश्चन स्वकर्मनिरता नित्यं ब्राह्मणा विजितेन्द्रियाः दानाध्ययनशीलाश्च संयताश्च प्रतिग्रहे नास्तिको नानृती वापि न कश्चिदबहुश्रुतः नासूयको न चाशक्तः न विद्वान् विद्यते क्वचित् न षडङ्गविदं नास्ति नाव्रतो न सहस्रदः न दीनः क्षिप्तचित्तो वा व्यथितो वापि कश्चन कश्चिन्नरो वा नारी वा Vinaji, continue. कश्चिन्नरो वा नारी वा न श्रीमान् नाप्यरूपवान् न श्रीमान् नाप्यरूपवान् द्रष्टुं शक्यमयोध्यायाम् द्रष्टुं शक्यमयोध्यायाम् नापि राजन्यभक्तिमान् नापि राजन्यभक्तिमान् वर्णेष्वग्र्यचतुर्थेषु वग्र्यचतुर्थेषु वग्रय वर्णेष्वग्रयचतुर्थेषु ग्रय नो ग्र्य
वर्णेष्वग्र्य वर्णेष्वग्रे वर्णेष्वग्रय चतुर्थेषु GRYA ग्र्य okay. वर्णेष्वग्र्य वर्णेष्वग्रय चतुर्थेषु देवतातिथि पूजकाः देवतातिथि पूजकाः तिथि नो तिथि पूजकाः देवतातिथि पूजकाः कृतज्ञाश्च वदान्याश्च कृतज्ञाश्च वदान्याश्च शूरा विक्रमसंयुताः शूरा विक्रमसंयुताः कश्चिन्नरो वा नारी वा न श्रीमान् नाप्यरूपवान् कश्चिन्नरो वा नारी वा न श्रीमान् नाप्यरूपवान् द्रष्टुं शक्यमयोध्यायां नापि राजन्यभक्तिमान् द्रष्टुं शक्यमयोध्यायां नापि राजन्यभक्तिमान् वर्णेष्वग्र्य चतुर्थेषु देवतातिथि पूजकाः वर्णेष्वग्रय चतुर्थेषु देवतातिथि पूजकाः कृतज्ञाश्च वदान्याश्च शूरा विक्रमसंयुताः कृतज्ञाश्च वदान्याश्च शूरा विक्रमसंयुताः कश्चिन्नरो वा नारी वा न श्रीमान् नाप्यरूपवान् द्रष्टुं शक्यमयोध्यायां नापि राजन्यभक्तिमान् वर्णेष्वग्रय चतुर्थेषु देवता ग्रयन क्रिय ग्रिय sorry not ग्रिय ग्रिय GRYA ग्रिय ग्रिय वर्णेष्वग्रय चतुर्थेषु देवतातिथि पूजकाः कृतज्ञाश्च वदान्याश्च शूरा विक्रमसंयुताः कश्चिन्नरो वा नारी वा न श्रीमान् नाप्यरूपवान् द्रष्टुं शक्यमयोध्यायां नापि राजन्यभक्तिमान् वर्णेष्वग्र्य चतुर्थेषु देवतातिथि पूजकाः कृतज्ञाश्च वदान्याश्च शूरा विक्रमसंयुताः लक्ष्मी जी ललिता जी दीर्घायुषो नराः सर्वे धर्मं सत्यं च संश्रिताः. We will save little time because both of you are champions in chanting, so I think we can do without further ado. दीर्घायुषो नराः सर्वे धर्मौ सत्यं च संश्रिताः दीर्घायुषो नराः सर्वे धर्मौ सत्यं च संश्रिताः सहिताः पुत्रपौत्रैश्च नित्यं स्त्रीभिः पुरोत्तमे सहिताः पुत्रः पौत्रैश्च Is there a putrah? Oh no. सहिताः पुत्रपौत्रैश्च नित्यं स्त्रीभिः पुरोत्तमे संहिताः पुत्रपौत्रैश्च नित्यं स्त्रीभिः पुरोत्तमे 1 minute, huh? 1, 2, 3, 4. We will do one by one and we will finish the chapter. Okay. So Lakshmi ji, I'll call you back again. Let Lalita ji continue. So that we not keep the last few verses balanced. We'll complete it. क्षत्रं ब्रह्ममुखं चासीत् वैश्याः क्षत्रमनुव्रताः क्षत्रं ब्रह्ममुखं चासीत्
वैश्याः क्षत्रमनुव्रताः वैश्याः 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 क्षत्रमनुव्रताः शूद्राः स्वकर्म निरताः त्रीन् वर्णानुपचारिणः शूद्राः स्वकर्मनिरताः स्त्रीन् स्त्रीनो वर्णानुपचारिणः स्त्रीनो त्रीन् स has gone visarga we have opened nirataha servant त्रीन् वर्णानुपचारिणः my dear स्त्रीवर्णानुपचारिणः it is not stree it is three it is not ओके stree ओके ओके sir has gone with the visarga ओके ओके त्रीन् वर्णानुपचारिणः सा तेनेक्ष्वाकुनाथेन पुरी सुपरिरक्षिता सा तेनेक्ष्वाकुनाथेन पुरी सुपरिरक्षिता यथा पुरस्तान्मनुना मानवेन्द्रेण धीमता यथा पुरस्तान्मनुना मानवेन्द्रेण धीमता योधानामग्निकल्पानां पेशलानाममर्षिणाम् योधानामग्निकल्पानां पेशलानाममर्षिणाम् सम्पूर्णाकृतविद्यानां गुहाकेसरिणामिव सम्पूर्णाकृतविद्यानां गुहाकेसरिणामिव आम्बोजविषये जातैः बाह्यिकैश्च हयोत्तमैः भोजविषयै जातैः बाह्विष्कैश्च हयोत्तमैः वनायुजैर्नदीजैश्च पूर्णा हरिहयोत्तमैः वनायुर्जैर्नदीजैश्च पूर्णा हरिहयोत्तमैः All five. दीर्घायुषो नुम Correct. from where we Hmm. no. दीर्घायुषो नराः सर्वे धर्मौ सत्यं च संश्रिताः सहिताः पुत्रपौत्रैश्च नित्यं स्त्रिभिः पुरोत्तमे क्षत्रं ब्रह्ममुखं चासीत् वैश्याः क्षत्रमनुव्रताः शूद्राः स्वकर्मनिरताः शूद्राः no. शूद्राः स्वकर्म विसर्गा सकार. ओके शूद्राः स्वकर्मनिरताः निरताः निरताः ओके शूद्राः स्वकर्मनिरताः त्रीन् वर्णानुपचारिणः सा तेनेक्ष्वाकुनाथेन पुरी सुपरिरक्षिता यथा पुरस्तान्मनुना मानवेन्द्रेण धीमता योधानामग्निकल्पानां पेशलानाममर्षिणाम् सम्पूर्णाकृतविद्यानां गुहाकेसरिणामिव आम्बोजविषये जातैः बाह्विकैश्च हयोत्तमैः वनायुजैर्नदीजैश्च नदीश्चैश्च no, नदीजैश्च वनायुजैर्नदीजैश्च पूर्णा हरिहयोत्तमैः very good. विन्ध्यपर्वत No I did no stop this much only we have done. दीर्घायुषो नराः सर्वे धर्मं सत्यं च संश्रिताः सहिताः पुत्रपौत्रैश्च नित्यं स्त्रीभिः पुरोत्तमे क्षत्रं ब्रह्ममुखं चासीत् वैश्याः क्षत्रमनुव्रताः शूद्राः स्वकर्मनिरताः त्रीन् वर्णानुपचारिणः सा तेनेक्ष्वाकुनाथेन पुरी सुपरिरक्षिता यथा पुरस्तान्मनुना मानवेन्द्रेण धीमता योधानामग्निकल्पानां पेशलानाममर्षिणां सम्पूर्णाकृतविद्यानां
गुहाकेसरिणामिव काम्बोज विषये जातैः गाहिकैश्च हयोत्तमैः वनायुजैर्नदीजैश्च पूर्णा हरिहयोत्तमैः. Final verses. We'll complete the chapter. Devi Gita will get delayed, but it is okay. We'll complete it. विन्ध्यपर्वतजैर्मत्तैः विन्ध्यपर्वतजैर्मत्तैः Oh, we have to do full line. Sorry. Purna Haimavatairapi पूर्णा हैमवतैरपि Madanvitairatibalaiः Matangaiः पर्वतोपमैः मदान्वितैरतिबलैः मातङ्गैः पर्वतोपमैः ऐरावतकुलीनैश्च महापद्मकुलैस्तथा ऐरावतकुलीनैश्च महापद्मकुलैस्तथा अञ्जनादपि निष्क्रान्तैः वामनादपि च द्विपैः द्वित्वा अञ्जनादपि निष्क्रान्तैः वामनादपि च द्विपैः भद्रैर्मद्रैर्मृगैश्चैव भद्रमन्द्रमृगैस्तथा भद्रैर्मन्द्रैर्मृगैश्चैव मन is not there. Madreir. मद्रैर् Madreir. भद्रैर् मन्द्रैर् No, I have Bhadrair. one. Madreir. makara there. Mrugaishchaiva. I have another makara there. भद्रैर्मद्रैर्मृगैश्चैव भद्रमन्द्रमृगैस्तथा Bhadramandраирбhadramргайः Mrugamandraishcha sa puri. Everywhere there is mandra, only first one is not there. So your book can be right, but I'll verify that. Okay. भद्रमन्द्रैर्भद्रमृगैः मृगमन्द्रैश्च सा पुरी नित्यमत्तै सदा पूर्णा नागैरचलसन्निभैः नित्यमत्तैः सदा पूर्णा नागैरचलसन्निभैः सायोजने द्वे च भूयः सत्यनामा प्रकाशते सायोजने द्वे च भूयः सत्यनामा प्रकाशते यस्यां दशरथो राजा वसञ्जनगदपालयत्. Is it Janagada or Jagada? यस्यां दशरथो राजा वसञ्जगदपालयत्. यस्यां दशरथो राजा वसन् जगदपालयत् तां पुरीं समहातेजा राजा दशरथो महान्. तां पुरीं समहातेजा राजा दशरथो महान् दशास शमितामित्रः नक्षत्राणीव चन्द्रमाः. सशास शमितामित्रः नक्षत्राणीव चन्द्रमाः तां सत्यनामा दृढ. Then we have to change over there. So that means in this 26th line only we have to change. I thought the 3 lines would match in the end. So we'll go back to the 26. सायोजने द्वे च भूयः सत्यनामा प्रकाशते. सायोजने द्वे च भूयः सत्यनामा प्रकाशते यस्यां दशरथो राजा वसन् जगदपालयत्. यस्यां दशरथो राजा वसन् जगदपालयत्. So those two will be same tune? The tune will be same for the 26th. So I thought when the verses, the lines are there, by the end we will go, but it will not fit over there. Tam purim samahateja raja dasharatho mahan. Ma'am, is it Varshaji, is it Purim or Purim? Purim. Poo short. Did I say Puri? Poo only. Poo short, very long.
तां Okay. पुरीं स महातेजा राजा दशरथो महान् तां पुरीं स महातेजा राजा दशरथो महान् दशास शमिता मित्रः नक्षत्राणीव चन्द्रमाः सशास शमिता मित्रः नक्षत्राणीव चन्द्रमाः दुटुल्य विन्ध्यपर्वत विन्ध्यपर्वतजैर्मत्तैः पूर्णाहैमवतैरपि मदान्वितैरतिबलैः मातङ्गैः पर्वतोपमैः ऐरावतकुलीवैश्च महापद्मकुलैस्तथा अञ्जनादपि निष्क्रात् Is it निष्क्रान्तैः? क्रान्तैः Okay. I had to make a correction there. Anjanadapi nishkrantaihi vamanadapi chadvishaihi भद्रैर्मद्रैर्मृगैश्चैव भद्रमन्द्रमृगैस्तथा भद्रमन्द्रैर्भद्रमृगैः मृगमन्द्रैश्च सा पुरी नित्यमत्तैः सदा पूर्णा नागैरचलसन्निभैः सायोजने द्वे च भूयः सत्यनामा प्रकाशते यस्यां दशरथो राजा वसन् जगदपालयत् तां पुरीं स महातेजा राजा दशरथो महान् सशास शमितामित्रः नक्षत्राणीव चन्द्रमाः वेरी गुड विन्ध्यपर्वतजैर्मत्तैः पूर्णाहैमवतैरपि मन्दा विन्ध्यपर्वतजैर्मत्तैः पूर्णाहैमवतैरपि मदान्वितैरतिबलैः मातङ्गैः पर्वतोपमैः ऐरावतकुलीनैश्च महापद्मकुलैस्तथा अञ्जनादपि निष्क्रान्तैः वामनादपि च द्विपैः भद्रैर्मद्रैर्मृगैश्चैव भद्रमन्द्रमृगैस्तथा भद्रमन्द्रैर्भद्रमृगैः मृगमन्द्रैश्च सा पुरी नित्यमत्तैः सदा पूर्णा नागैरचलसन्निभैः सायोजने द्वे च भूयः सत्यनामा प्रकाशते यस्यां दशरथो राजा वसं जगदपालयत् तां पुरीं स महातेजा राजा दशरथो महान् शशास शमिता मित्रः नक्षत्राणीव चन्द्रमाः तान् सत्यनामान् दृढतोरणार्गलाम् तां सत्यनामान् दृढतोरणार्गलाम् गृहैर्विचित्रैरुपशोभितां शिवाम् गृहैर्विचित्रैरुपशोभितां शिवाम् पुरीमयोध्यां नृसहस्रसङ्कुलाम् पुरीमयोध्यां नो नृसहस्र पुरीमयोध्यां नृहसहस्रसङ्कुलाम् दशास वै शक्रसमो महीपतिः सशास वै शक्रसमो महीपतिः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे षष्ठः सर्गः हरि ओम् बालकाण्डे षष्ठः सर्गः हरि ओम् तां सत्यनामान् दृढतोरणार्गलाम् तां सत्यनामान् दृढतोरणार्गलाम् तां सत्यनामान् दृढतोरणार्गलाम् गृहैर्विचित्रैरुपशोभितां शिवाम्
पुरीमयोध्यां नृसहस्रसङ्कुलां सशास वै शक्रसमो महीपतिः। ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे षष्ठः सर्गः। हरि ओम्। Very good. By his grace only, something happened and which was not in the schedule. We completed it in this. That grace comes in which way, but we have delayed daily Gita. But we have completed this task. When the mind is there that we have to read, we have to complete somehow, we will complete. Tam satyanama dridhatoranargala गृहैर्विचित्रैरुपशोभितां शिवा पुरीमयोध्यां नृसहस्रसङ्कुलां शशास वै शक्रसमो महीपतिः। ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे षष्ठः सर्गः। हरि ओम्। Jai Shri Ram. So with his krupa, we have completed one more chapter today, like a bonus round. But there's a lot to read. Please read this chapter, also the next chapter, and come with the meaning, and we continue. Let's end and quickly join the daily Gita. We have 18 chapter to do over there. So it's going to be late over there as well. Let's do the closing prayers. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om Shri Sita Ramachandrarpanamastu. Jai Shri Ram. Hari Om everyone. Thank you. Thank you for joining and thank you for being throughout and not leaving, though we have delayed it by good 1 hour, I guess. So almost. Okay. I hope there are no Thank you, doubts. Varshaji. I I'm hope there are excited no when you doubts. If take there are extra any time. doubts, please give me a personal WhatsApp message. Sorry, Lakshmiji, what did you say? Sorry, I was saying that it is exciting for us when you extend it because I think sometimes it's just nice to just continue chanting. Yes, sometimes it's the flow, sometimes it happens. It was not in, I thought we will stop somewhere at 12 or 15 or under 20 somewhere verses, but then when you see that, you want to complete it. So thank you everyone for holding the fort and waiting. Let's join daily Gita. Hari Om. Hari Om. Hari Om. Hari Om. Hari Om, Varshaji. Hari Om. Hari Om. Varshaji. Hari Om ji.